ॐ मा सामीधाग्निन्दुवस्याता घृतैर्बोधायातातिथिं मा आस्मिन्हव्याजुहोताना सुसामिद्धाय शोचिखे घृतान्तिवरञ्जुहोताना अग्नाये जाता वेदासे तन्तवासामिद्भिराङ्गिरो घृते न वर्धयामासि बृहच्छोचा जाविष्ठिया उपतवाग्ने हाविखमातिर्घृता चीर्जन्तु हर्जात जुखसवासामिधो मामा भूर्भुवः सवर्द्यौरिवा भूम्ना पृथिवी वब्बरिम्णा तस्यास्ते पृथिवी देवाय जानि पृष्ठेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरकरामि दासादन्नमातरं पुराः पितरञ्च परायन् स्वाः अन्तश्चारातिरोचानास्यपराणादपानाति व्यखियन्नमाहि खो दिवां मा त्रिग्मूषद्धामव्यराजातिवाक्पतङ्गायाधीयते प्रातिवस्तोराहद्युभिः अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्याः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चाः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चाः स्वाहा ज्योतिः सूर्याः सूर्यो ज्योतिः स्वाहा साजूर्देवेन सावितरा साजूरात्र्येन्द्रावत्या जुखाणो अग्निर्वेतु स्वाहा साजूर्देवेन सावितरा साजूरुखासेन्द्रावत्या जुखाणः सूर्यो वेतु स्वाहा उपपरायन्तो अध्वारं मन्तरं वोचे माग्नाये आरे अस्मे चाशृण्णवाते अग्निर्मूर्धा दिवाः काकुतपातिः परेथिव्या आयां मा तापाग्गुरेताग्गुंसि जिन्नवाति उभावामिन्दराग्नी आहुवधिया उभाराधसाः सहमादयध्यै उभादातारावीखाग्गुरायीणामुभावाजस्यासाताये हुवे वाम्म अयन्ते जो निरृत्वीयो जातो जातो आरोचथाः तञ्जानन्नग्न आरोहाथानो वर्धयारयिम् आयामिह पराथामोधायि धातृभिरे होता जजिष्ठो अध्वारे खरीड्याः जामपनावानो भरे गावो भीरुरुचुर्वाने खुचित्रं विभवं विषे विषे अस्य परतनामानुद्युतग्गुं शुकरान् दुदुहरे अहरायाः
पया सहस्रसामरेखिम् तनूपा अग्ने सीतान्नवां मे पाह्यायुर्दा अग्नेस्यायुर्मे देहि वर्चोदा अग्नेसि वर्चो मे देहि अग्ने जन्मे तन्नवा ऊनां तन्नम आप्रेण इन्धानास्तवाशतग्गुहिमाद्युमन्तग्गु सामिधीमहि वायसवन्तो वायसकृतग्गु सहस्रवन्तः सहस्रकृताम् अग्ने सापत्नादाम् भनामदब्धासो आदाभ्याम् चित्रावासो समस्तिते पारमशीय सन्तवामग्ने सूर्यस्य वर्चसा गथाः समरेखीणाग्नुस्तु तेन साम्प्रियेण धाम्ना समहमायुखा सम्वर्चसा सम्वरजया सग्गुरायसपोखेणग्मिखीय अन्धस्थान्धो वो भक्षीयमहस्थमहो वो भक्षीयोर्जस्थोर्जम्बो भक्षीयरायसपोखस्थरायसपोखाम्बो भक्षीय रेवातीरामध्वमस्मिन्योनावस्मिन् गोष्ठेऽस्मिल्लोकेऽस्मिन् क्षाये इहैवस्तमापगात सग्गुहितासि विषवारूप्यूर्जाम विषगौपत्येन उपतवाग्ने दिवे दिवे दोखावस्तर्धिया वयाम् नमो भरन्त एमासि राजन्त मध्वराणां गोपां रेतस्यादि दिविम् वर्धमानग्सवेदमे सनाः पीते वासूना वेग्ने सुपायनो भव स च सवानाः स्वस्ताये अग्ने त्वान्नो अन्तम उतत्राता शिवो भवाब्बरुथ्याः वासुरग्निर्वासुशरवा अच्छानक्षद्युमत्तमग्गुरायिन्दाः तन्तराशोचिष्ठादि दिवाः सुम्ना यनूनामीमहे साखिभ्याः स नो बोधिश्रुधि हवमुरुखियाणो अघायतः समसमात इड एजित एहि काम्या एत मयि वः कामधारणं भूयात सोमानग्सवराणां क्रेणो हि ब्रह्माणसपाते कक्षीवान्ताञ्ज औषिजाः जोरेवान्यो अमीवः वसुवित्पुष्टिवर्धनाः स नः शिखकतूजस्तुरः मानः शग्गुंसो अररुखो धूर्तिः पराणां मर्त्यस्य रक्षाणो ब्रह्माणसपाते माहित्रीणामवोस्तुद्युक्षां मितरस्यार्जम्णः दूराधारेखां वारुणस्य नाहि ते खा ममा च ननाध्वा सुब्बाराणेखु
ईशेरिपुरागशग्गुंसाः ते हि पुत्रासो आदितेः पराजीवासे मर्त्याय ज्योतिर्जच्छन्त्यजस्राम् कदाचनस्तारीरसीनेन्द्रासश्चासीदाशुखे उपोपेन्नु मघवन्न भूय इन्नु ते दानन्देवस्या पृच्यते। ते दूडाभोराथो समाउ अश्नोतु विषवताः येन रक्षासि दाशुखाः भूर्भुवः स्वः सुपराजाः पराजाभिः स्याग्गुंसु वीरो वीरैः सुपोखः पोखैः नर्जपराजां मे पाहिषग्गुस्या पाशून् मे पाह्यथर्जापितुं मे पाहि आगन्मभिषवावेदसामसमभ्ययां वासु वित्तामां मा अग्ने सम्राडाभिद्युं मनामाभिसह आयच्छसव आयामग्निर्गृहा पातिर्गारेहा पत्याः पराजाया वासु वित्तामाः अग्ने गृह पाते भिद्युं मनामाभिसा यच्छसव आयामग्निः पुरीक्ष्यो रायिमान् पुष्टिवर्धानाः अग्ने पुरीक्ष्या भिद्युं मनामाभिसाः आयच्छसव गृहामा बिभीतमावे पद्धवामूर्जं बिभरत एमासि ऊर्जं बिभरद्वाः सुमनाः सुमेधा गृहानै मीमनसा मोदमानः जेखा मध्ये तिपरावासान्ये खुसौ मानसो बाहुः गृहानुपभ्वायामहे तेनो जानन्तु जानतः उपाहूता इह गाव उपाहूता अजावयः अथो अन्नस्य कीलाल उपाहूतो गृहे खुनः क्षेमाय वः शान्त्यै परापद्ये शिवग्ंषग्मग्ंषञ्जोः षञ्जोः प्रघासिनो हवामहे मरुतश्चारिषा दशः करम्भेण स जोखसः यद्ग्रामे जदरण्ये यत्सभायां जदिन्द्रिये जदेनश्चक्रेमाभ्वयमिदं तदवयजामहे स्वाः मोखूण इन्द्रात्र पृत्सु देवैरस्ति हिखमाते सुखमिन्नवयाः महश्चिद्यस्यामीढुखो जव्याः विखमातो मारुतो वन्दते गीः अकरन् कर्म कर्म कृतः सहब्बाचा मायो भुवा देवेभ्यः कर्म कृतवास्तं प्रेतः स च भुवः आवाभृथा नीचुं पूर्णानि चेरुरासि नीचुं पूर्णः अवदेवैर्देवाकृतमेनो यासिखमवामर्त्यैर्मर्त्या कृतं पुरुरावणो देवारिखस पाहि
पूर्णादर्भिपरा पत सुपूर्णा पुनरा पत वसने विक्रीण वहा इहमूर्जग्मु शतक्रतो देहि मे ददामि ते निमेधे निते दधे निहारञ्च हरासि मे निहाराणि ते स्वाहा अक्षन्नमी मदन्तस्यावप्रिया अधूखत अस्तो खात सवभानावो विपरा नाविष्ठाया माती जो जान्विन्दरते हरी सुसंदरे शांतवा भयं माघवन्नवन्दिखी माही प्राणूनां पूर्णबन्धुरस्तुतो जासि वशाँ अनुजो जान्विन्दरते हरि मनोन्नवाभामहे नाराशग्गुंसे नस्तोमेन पित्रेणाञ्च मन्मभिः आ न एतु मनः पुनः कर्तवे दक्षाय जीवसे ज्योक्चासूर्जान्द्रेशे पुनर्नः पितरो मनो ददातु दैव्यो जनः जीवम्बरातग्ंस चे महि वायग्सोमव्रते तव मानस्तानु कुबिभ्रातः परजावन्तः स चे माहि एखते रुद्रभागः सहस्रवसराम्बिकया तञ्जुखसवसवाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमज्जवदेवन्त्र्यम्बकम् जथा नोऽव्यसस्कार्द्यथा नः श्रेयसस्कार्द्यथा नोऽव्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम् सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामरेतात त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीय मामुतः एतत्ते रुद्रावसन्ते न परो मुजवतोतिः अवतत धन्वापि नाकावसः कृत्तिवासा अहिग्सन्नः शिवोतिः त्र्यायुखाञ्जमदग्नेः कश्यपस्यत्र्यायुखाम् जद्देवे कृत्र्यायुखान्तन्नो अस्तु त्र्यायुखाम् शिवो नामासि स्वधीतिस्ते पिता नमस्ते अस्तु मामाहिग्गुंसि निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय सपोखाय सुपरजास्तवाय सुवीर्जाय